नमस्कारः मित्राणि BSSK केवञ्चरि यूट्यूब चैनल पक्षतः अहं गणेशराव। मित्राणि अद्यतनप्रसङ्गः अस्माकमस्ति काव्यशास्त्रम्। काव्यशास्त्रीयग्रन्थानां परिचयः, तेषां ग्रन्थकाराणां नामः, भिन्नभिन्न अलङ्कारिकानां दिशां, काव्यलक्षणम् इत्यादि विषये अद्य चर्चां करिष्यामः। तर्हि आगच्छन्तु। प्रथमः काव्यशास्त्रीय षड् सम्प्रदायः विषये चर्चा भवतु। तर्हि षड् सम्प्रदायाः सन्ति। के षड् सम्प्रदाय? प्रथमं तु रस सम्प्रदाय, अलङ्कार सम्प्रदाय, रीति सम्प्रदाय, ध्वनि सम्प्रदाय, वक्रोक्ति सम्प्रदाय, औचित्य सम्प्रदाय। मित्राणि, इतः एव प्रश्नाः प्रायः संस्कृत प्रतियोगिता परीक्षायां भवति एव, समागताः भवन्ति एव। अतः प्रायः नेट भवतु, बीएड भवतु वा स्नातक विशिष्टाचार्य परीक्षायां सर्वत्र एव प्रतियोगिता परीक्षायामेव इतः एव काव्यशास्त्रम् आधारीकृत्य एव प्रश्नाः समागताः भवन्ति। यथा प्रश्नाः भवेत् तदेव वयम् अद्य आलोचनं करिष्यामः। तर्हि षड् सम्प्रदायः प्रथमः अस्ति रससम्प्रदायः। रससम्प्रदायस्य प्रवर्तकः तथा प्रमुख आचार्यः कः अस्ति? एवं रूपेण अपि प्रश्नाः समागताः भवति। रससम्प्रदायस्य प्रवर्तकः प्रमुख आचार्य भरतः। अन्ये ये आचार्याः सन्ति रससम्प्रदाय भजराज, भट्टनायक, विश्वनाथ, राजशेखर, केशवमिश्र, शारदनाथ। तर्हि केन प्रकारेण प्रश्नः भवति अत्र? एवं भरतो, भजराज, भट्टनायक, पुनः वामन अत्रैव विकल्प मध्ये भवति। सः एव प्रश्नं करोति, इतः एतेषु कः एव रससम्प्रदायस्य आचार्य नास्ति? एवं प्रश्नः एव भवति। अतः मनसि स्थापयन्तु। रससम्प्रदायस्य प्रवर्तकः भरतः, भोजराज, भट्टनायकः, विश्वनाथ, राजशेखर, केशवमिश्र, शारदनाथ। प्रायः अहं दृष्टवान् विश्वनाथ कस्य सम्प्रदायस्य आचार्य इति प्रश्न प्रायः अहं दृष्टवान्। तर्हि विश्वनाथ रससम्प्रदायस्य आचार्य, विश्वनाथ रससम्प्रदायस्य आचार्य। तदेव अलङ्कार सम्प्रदायस्य प्रवर्तक प्रमुख आचार्य भामः। सः प्रश्नं करोति, अलङ्कार सम्प्रदायस्य प्रमुख आचार्य कः इति? तर्हि भामः। तथैव अलङ्कार सम्प्रदाये ये आचार्याः आगच्छन्ति, दण्डी, उद्भट, प्रतिहरेन्दुराजः, रुद्रट, जयदेव, अप्यय दीक्षित। तदेव रीति सम्प्रदायस्य प्रवर्तकः अस्ति वामनः। प्रमुख आचार्य अपि प्रवर्तकः अपि। ध्वनि सम्प्रदाय तथैव ध्वनि सम्प्रदायः आनन्दवर्धन प्रवर्तकः, प्रमुख आचार्य अपि। रयकः मम्मट, अभिनवगुप्त, जगन्नाथ। तथैव वक्रोक्ति सम्प्रदायस्य आचार्य प्रमुख आचार्य अस्ति कुन्तकः। तथैव औचित्य सम्प्रदायस्य प्रवर्तकः अस्ति क्षेमेन्द्रिय। रस सम्प्रदायस्य भरत प्रमुख आचार्य। अलङ्कार सम्प्रदायस्य भामः, रीति सम्प्रदायस्य वामनः, ध्वनि सम्प्रदायस्य आनन्दवर्धन, वक्रोक्ति सम्प्रदायस्य कुन्तकः, औचित्य सम्प्रदायस्य क्षेमेन्द्र। एवं इतः एव प्रश्नाः समागताः अपि भवन्ति। अतः एतत् एव मनसि स्थापनीयम्। अनन्तरं गच्छामः आलङ्कारिका दिशा, भिन्न अलङ्कारिकानां दिशा, काव्यलक्षणम्। काव्यप्रकाशकारः, पश्यन्तु, काव्यप्रकाशः अलङ्कारग्रन्थः अस्ति, काव्यलक्षणग्रन्थः अस्ति। प्रथमः काव्यप्रकाशः आचार्य मन्मथ कृत काव्यप्रकाशः। एवं अपि प्रश्नः भवति,
काव्यप्रकाशस्य रचनाकारः कः? तर्हि मम्मटः। मम्मटस्य मतानुसारं मन्मथकाव्यलक्षणं प्रसंगे वदति तद्दोषो शब्दार्थो सुगुणवनरङ्कृतिः पुनः क्वापि। काव्यप्रकाशस्य प्रथम उल्लासे अस्ति। तर्हि एवं प्रश्नः अपि भवति तद्दोषो शब्दार्थो सुगुणवनरङ्कृतिः पुनः क्वापि कस्य काव्यलक्षणं? तदेव विकल्पाः उपलभ्यन्ते विश्वनाथ, आनन्दवर्धन, मम्मट, कुन्तकः। तर्हि समुचितम् उत्तरं मम्मट। तद्दोषो शब्दार्थो सुगुणवनरकृतिः पुनः क्वापि। तदेव साहित्यदर्पणस्य रचनाकारः आचार्य विश्वनाथ। वाक्यरसात्मकं काव्यं। साहित्यदर्पणस्य प्रथम परिच्छेदे विश्वनाथ वदति काव्यलक्षण प्रसंगे वाक्यरसात्मकं काव्यं। तदेव रसगंगाधरकारः पंडित रसगंगाधरः ग्रन्थस्य रचनाकारः भवति, ग्रन्थकारः अस्ति पंडितराज जगन्नाथ। पंडितराज जगन्नाथ अस एव काव्यलक्षण प्रसंगे वदति रमणीयार्थ प्रतिपादक शब्दः काव्यं। रमणीयार्थ प्रतिपादक शब्दः काव्यं। तदेव काव्यालंकारः कारः भामः। भामस्य काव्यालंकार ग्रन्थे काव्यस्य लक्षण प्रसंगे वदति शब्दार्थो सहितो काव्यं। शब्दार्थो सहितं काव्यं कस्य काव्यलक्षणमस्ति? भामः। तस्य काव्य अलंकार ग्रंथे एव काव्यस्य लक्षणम् एवं रूपेण सः वदति। तदेव वक्रति काव्य जीवितम्। वक्रति जीवितम् कुन्तकस्य वक्रति जीवितम्। तस्य मतानुसारं काव्यलक्षणं भवति वक्रति काव्य जीवितम्। तदेव काव्यालंकार सूत्र वामनः। वामन काव्यालंकार सूत्रकारः वामनः। वामन दिशा काव्यलक्षणं भवति रीतिरात्मा काव्यस्य। रीतिरात्मा काव्यस्य। तदेव धन्यालककारः आनन्दवर्धन। आनन्दवर्धनस्य धन्यालके तत्र सः काव्यलक्षणं विषये वदति काव्यस्य आत्मा धनिः। काव्यस्य आत्मा धनिः। काव्यदर्श दंडिनः काव्यदर्श। काव्यदर्श काव्यदर्श ग्रंथे दंडी वदति काव्यलक्षण प्रसंगे शरीरं तावद्दिष्टार्थ व्यविच्छिन्न पदावलिः काव्यम्। तदेव औचित्य विचार्य क्षेमेन्द्रस्य औचित्यो विचारं ग्रंथे सर्व काव्यलक्षणं प्रसंगे वदति औचित्यं रससिद्धस्य स्थिरं काव्यस्य जीवितम्। क्षेमेन्द्रो औचित्य विचार्य अलंकार ग्रंथे काव्य ग्रंथे ग्रंथलक्षण ग्रंथे वदति औचित्यं रससिद्धस्य स्थिरं काव्यस्य जीवितम्। तदेव अग्निपुराण कस्य? व्यासस्य अग्निपुराणः। संक्षेपात् वाक्यं इष्टार्थ व्यवच्छिन्ना पदावली अथवा काव्यं स्फुरदालंकारं गुणवत् दशावर्जितम्। तर्हि अग्निपुराणे व्यासः वदति काव्यस्य लक्षण प्रसंगे संक्षेपात् वाक्यं इष्टार्थ व्यवच्छिन्नाः पदावली अथवा काव्यं स्फुरदात् अलंकार गुणवत् दशवर्जितम्। तदेव भजस्य शृंगार प्रकाश। भजः शृंगार प्रकाशे वदति काव्यस्य लक्षण प्रसंगे ओदोषो गुणवत् काव्य अलंकार अलंकृतं रसान्वितं कवि कुर्वन् कृतिकृतिं च विन्दन्ति। भजस्य शृंगार प्रकाश ग्रंथे काव्यस्य लक्षण प्रसंगे भजः वदति ओदोषो गुणवत् काव्यम् अलंकारे अलंकृतं रसान्वितं कवि कुर्वन् कृतिकृतिं च विन्दन्ति। तर्हि एतदपि बहु महत्वपूर्णः अस्ति, अतः एतदपि मनसि स्थापनीयं। प्रायः मन्मथदिशा भवतु, पंडितराज जगन्नाथ भवतु, विश्वनाथस्य मत तु सर्वदा एव आगच्छति। भामस्य, कुन्तकस्य, वामनस्य
आनन्दवर्धनस्य प्रायः सर्वमेव महत्त्वपूर्णमस्ति। अतः मनसि स्थापनीयं। प्रायः यत्र कुत्रापि संस्कृत प्रतियोगिता परीक्षा बीएड भवतु, पीजी भवतु, एमफिल भवतु, नेट भवतु, पीएचडी भवतु, इतः एव प्रश्नाः समागताः भवन्ति। अतः मनसि स्थापयन्तु प्रयत्नं पूर्वकं धैर्येण सह। इदानीं पश्यामः काव्य शास्त्र में अलंकार की संख्या। काव्य शास्त्र में अलंकार की संख्या अग्नि पुराणे कति अलंकार विषय वर्णना अस्ति, अग्नि पुराणे कति अलंकार विषय वर्णना अस्ति इत्यादि विषय पश्यामः। आगच्छन्तु। तर्हि प्रथममस्ति नाट्यशास्त्र, भरतस्य नाट्यशास्त्र। नाट्यशास्त्र कस्य कृति अस्ति एवं अपि प्रश्नः भवति। अतः नाट्यशास्त्र भरतस्य नाट्यशास्त्रे कति उपमा, रूपक, दीपक और जमक कुल 4 अलंकार। अलंकार की संख्या 4 इति विषये भरतस्य नाट्यशास्त्र ग्रंथे उल्लेखः वर्तते। उपमा अलंकारः, रूपक, दीपक और जमक अलंकारः, 4 अलंकारः विषये एव चर्चा भवति। नाट्यशास्त्र भरतदिशा, भरतस्य नाट्यशास्त्रानुसारं 4 अलंकारः। तथैव अग्निपुराणे, अग्निपुराणे शब्द अलंकार 9, अर्थ अलंकार 8, उभय अलंकार 6, कुल 23 अलंकार, 23 अग्निपुराण दिशा अलंकार नाम संख्या। विष्णु धर्मोत्तर पुराणे 18 काव्य अलंकार। भामस्य काव्य अलंकार तु अलंकार नाम संख्या अस्ति 38। काव्यदर्श दंडी, दंडिनः काव्यदर्श ग्रंथे अपि 38 अलंकारः अस्ति इति उल्लेखः वर्तते। काव्य अलंकार रस संग्रह उद्भट तु 41 अलंकारः सन्ति इति उद्भट वदति काव्य अलंकार संग्रह ग्रंथे। तथैव सप्तमः काव्य अलंकार ग्रंथः अस्ति रुद्रटस्य। रुद्रटस्य काव्य अलंकार तो काव्य अलंकाराः सन्ति 51। तथैव भोजराजस्य सरस्वती कंठाभरणम्। तत्रैव अलंकाराणां संख्या कति संख्या सन्ति 72 अलंकाराः सन्ति, 72 वास्तविक। तथैव काव्य प्रकाशकारः मन्मथः दिशा अलंकाराणां संख्या भवति 67। ओंकार सर्वस्य रुय्यकस्य अलंकार सर्वस्य ग्रंथे उल्लेखः अस्ति अलंकाराणां भेदः 78। तथैव साहित्य दर्पण विश्वनाथ दिशा अलंकाराणां संख्या कति अलंकाराः सन्ति इत्युक्ते 78 अलंकाराः। चंद्रालक जयदेवस्य लक्षण काव्य लक्षण ग्रंथः अस्ति चंद्रालकः। तत्र तु 100 अलंकार भेदाः सन्ति। तथैव कुवलयानंद अप्पेय दीक्षितस्य तत्रैव 120 अलंकाराः, 120 अलंकाराः। प्रायः आगच्छति भरतस्य नाट्यशास्त्र दिशा। तथैव भामस्य काव्यदर्शदण्डिनः। पुनः आगच्छति काव्य प्रकाशकार मन्मथ दिशा, साहित्य दर्पणकार दिशा। एतेषां दिशाम् एव अलंकाराणां संख्या एव प्रश्नाः प्रायः भवति। अतः एतदपि महत्वपूर्णं मनसि स्थापयन्तु। यत्र कुत्रापि संस्कृत प्रतियोगिता परीक्षा भवति, बीएड भवतु, नेट भवतु, एमए भवतु, एमफिल भवतु, पीएचडी भवतु, यत्र कुत्रापि प्रतियोगिता परीक्षायाम् एव इतः एव प्रश्नाः एव समागताः भवन्ति। अतः मनसि स्थापयन्तु। अनन्तरं गच्छामः
आचार्य भरत प्रतिपादित रससूत्र भरतस्य पश्यामः उपरि एव आचार्य भरत और धनंजय के अनुसार नाटक में 8 रस माने गए हैं। तर्हि आचार्य भरतस्य मतानुसारं नाट्ये कति रसाः सन्ति एवं अपि प्रश्नाः समागताः भवन्ति। अतः नाट्यशास्त्रमनुसारम् अथवा धनञ्जयस्य दशरूपकं दिशा भवतु तत्रैव अष्टरसा काव्ये अष्टरसाः सन्ति। अष्टौ नाट्ये रसाः स्मृतयः नाट्यशास्त्रं प्रायतः नवरसाः भवन्ति एव। शृंगार हास्य करुण रौद्र वीर भयानक विवश्च अद्भुत शान्तः तु नवरसाः भवन्ति, परन्तु भरतस्य नाट्यशास्त्र तथा धनञ्जयस्य मतानुसारम् अष्टौ रसाः सन्ति इति ते एव स्वीकुर्वन्ति। प्रायः एतदेव प्रश्नः समागतः, इतः प्रश्नः प्रायः आगच्छति एव। मनसि स्थापयन्तु भरतदिशा नाट्यशास्त्रकार भरतदिशा पुनः धनञ्जयस्य मतानुसारं काव्ये अथवा नाट्ये अष्टरसाः एव सन्ति। तदेव अभिनव गुप्त एवं आचार्य मनमट आदि शांत रस को नवम रस के रूप में स्वीकार किया है। तर्हि अभिनव गुप्त आचार्य मनमट नवरस इति स्वीकुर्वन्ति, शान्तो अपि नवम रसः इति स्वीकुर्वन्ति। एतदपि मनसि स्थापनीयम्। शान्तो अपि नवम रसः केन उक्तम्? तत्रैव अभिनवगुप्ता पुनः मनमठाचार्य। रुद्रट ने प्रयाण नामक 10वीं रस की उद्भावना की। 10वीं रस प्रयाण, रुद्र जी ने प्रयाण नाम की 10वीं रस की उद्भावना की। तथा रूप गोस्वामी ने भी भक्ति रस को प्रधान रस माना है। विश्वनाथ नवम रस के अतिरिक्त वात्सल्य नामक रस को भी स्वीकार किया करते हैं। विश्वनाथ अपि नवरस के अतिरिक्त रस रूपेण वात्सल्य रसम तु रस रूपेण सह विश्वनाथ साहित्य दर्पणे एवं अंगीकरति। भवभूति ने करुण रस को एक ही मात्र मूल मानते हैं। एक रस करुण एवं भवभूति विशेष्यते। एतदपि मनसि स्थापनीयम्। भवभूति ने करुण रस की को ही एकमात्र मूल रस मानते हैं। एक रसः करुण रसः कः स्वीकरति भवभूति। तस्य उत्तर रामचरितं नाटकं तु सर्वजना धृतं सर्वप्रसिद्धं च। आगच्छन्तु इदानीम् आचार्य भरत प्रतिपाद्य रससूत्रम् आचार्य भरत मतानुसारं रससूत्रं पश्यामः। आचार्य भरत द्वारा नाट्यशास्त्र में प्रतिपादित रससूत्र विभावानु व्यभिचारी संयोगात् रस निष्पत्ति। विभाव अनुभाव व्यभिचारी संयोगात् रस निष्पत्ति, अर्थात विभाव अनुभाव और व्यभिचारी भाव के संयोग से रस की निष्पत्ति होता है, रस की उत्पत्ति होता है। विभाव अनुभाव व्यभिचारी भाव के संयोग से एवमपि प्रश्न समागतः भवन्ति। इतः विभाव अनुभाव व्यभिचारी भाव तदेव अन्य कः विकल्प तत्रैव दास्यति। स वदिष्यति भरतदिशा कस्य संयोगेन रसस्य उत्पत्ति, एतेषु कस्य संयोगेन रसस्य निष्पत्ति रसस्य उत्पत्ति नैव भवति इति प्रश्नः अपि भवति। चतुरताया सह एव प्रश्नाः समागताः भवन्ति। विभाव अनुभाव व्यभिचारी भाव, सुखो भाव वा शृंगारो भाव एवमपि विकल्प दास्यति विकल्पेषु। अतः जे रससूत्रं भरतस्य सम्यक्तया जानाति स एव उत्तरं दातुं शक्यते। विभाव अनुभाव व्यभिचारी भाव संयोगात् रस निष्पत्ति नाम रसस्य उत्पत्ति कथं भवति इत्युक्ते विभावान्
अनुभावेन व्यभिचारी भावेन एतानां संयोगेन रसस्य उत्पत्ति भवति। पुनः अत्रापि इतोपि प्रश्नाः समागताः भवन्ति। रसस्य साहित्यशास्त्र में रस की संख्या, साहित्य शास्त्र में रस की संख्या, रसाः यत्र विद्यन्ते तेषां स्थायी भाव। सः प्रश्नं करोति वीररसस्य स्थायी भाव कः? तर्हि वीररसस्य उच्चाः, तस्य वर्णविषये, देवताविषये अपि प्रश्नाः समागताः भवन्ति। आगच्छन्तु पश्यामः। शृङ्गाररसस्य स्थायी भाव अस्ति रति, तस्य वर्णः श्यामवर्ण, देवता का अस्ति? विष्णु अस्ति। वीररसः, वीररसस्य स्थायी भाव भवति उच्चाः, सुवर्णं, तस्य वर्णः किं? सुवर्णवत्, सुवर्णसदृश, देवता महेन्द्रः अस्ति। तथैव विभश्च रसः, विभश्च रसस्य स्थायी भाव जुगुप्सा, तस्य वर्णः तु नीलवर्णः, देवता महाकाल। रौद्ररसः अस्ति, रौद्ररस क्रोधः, क्रोधः स्थायी भाव क्रोधः रौद्ररसस्य, वर्णः रक्तवर्णः, देवता रुद्रः। तथैव हास्यरसः अस्ति, हास्यरसस्य स्थायी भाव अस्ति हासः, तथैव तस्य वर्णः अस्ति, हास्य रसस्य वर्णः शुक्रवर्ण, देवता प्रमथ। तथैव अद्भुतरसः अस्ति, अद्भुतरसस्य स्थायी भाव विस्मयः अस्ति, वर्णः अस्ति पीतवर्णः, देवता अस्ति ब्रह्मा। तथैव भयानकरसः, भयानकरसः अस्ति, अस्य स्थायी भाव भयोः अस्ति, वर्णः अस्ति कृष्णवर्ण, देवता अस्ति काल। करुणरस, करुणरसस्य स्थायी भाव अस्ति शकः, शकस्य वर्णः भवति कपोतवर्ण, देवता अस्ति यमः। तथैव शान्तरसः, शान्तरसस्य स्थायी भाव भवति निर्वेदः अर्थात समः, तस्य वर्णः कीदृश इत्युक्ते कुन्द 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 पुष्पवत्, कुन्द पुष्पवत्, देवता अस्ति श्रीनारायण। आचार्य भरत धनंजय अनुसार नाट्य में 8 रस माने जाते हैं। ओष्ठौ नाट्य रसः स्मृता, एतत्तु पूर्वमेव चर्चा अभवत्। अतः अनन्तरम् एतदपि महत्वपूर्णम्। आचार्य भरत प्रतिपादित रससूत्र की व्याख्याकार, भरतेन लिखितं रससूत्रं, तस्य व्याख्याकारः के सन्ति पश्यामः। भट्टलल्लटः, भट्टलल्लटः प्रथमः अस्ति व्याख्याकारः, तस्य समयः नवम शताब्दी। मतः उत्पत्तिवादः, उत्पत्तिवादस्य आचार्यः अस्ति भट्टलल्लटः। मीमांसा दर्शनम् आधारीकृत्य, मीमांसा दर्शनस्य दर्शनेन सह अस्य सम्बन्धः अस्ति भट्टलल्लटस्य। तदेव शङ्कुकः, एतस्यापि समयः प्रायः नवम शताब्दी। एतत्तु शङ्कुकः अनुमितिवादः, न्यायदर्शनस्य न्यायदर्शनेन सह अस्य सम्बन्धः शङ्कुकः अनुमितिवादः। भट्टनायकः एकादशवी शताब्दी भुक्तिवादः, सांख्य दर्शनेन सह सम्बन्धः। तथैव अभिनवगुप्त, अभिनवगुप्त अस्यापि एकादश शताब्दी अभिव्यक्तिवाद व्यङ्ग्य व्यञ्जक शैव वा वेदान्त दर्शनेन सह सम्बन्धः अस्य अस्ति। तर्हि केन प्रकारेण प्रश्नः इतः एव समागताः भवन्ति। शङ्कुकः कस्य वादस्य स्वीकरोति वा कस्य वादस्य आचार्यः अस्ति, एवं प्रश्नः। विकल्प मध्ये उत्पत्तिवाद, अनुमितिवाद, भुक्तिवाद, अभिव्यक्तिवाद। तर्हि शङ्कुकः अनुमितिवादः, एवं प्रश्नः भवति। वा भुक्तिवादः वाद आचार्य भट्टनायकः कस्य
कस्य दर्शनस्य अनुयायी अस्ति? भुक्तिवाद भट्टनायकः कस्य दर्शनस्य अनुयायी अस्ति? भुक्तिवाद भट्टनायकः। तर्हि समुचितं विकल्प मीमांसा न्याय सांख्य वेदांत। तर्हि भक्तिवादः भट्टनायकः सांख्य दर्शनस्य अनुयायी अस्ति। अस्मापि भविष्यति अभिनवगुप्तः अस्य समयः कः इति। नवम शताब्दी, दशम शताब्दी, एकादश शताब्दी, द्वादश शताब्दी। विकल्पेषु समुचितम् उत्तरं चिनोतु, यतोहि प्रश्नः भविष्यति अपि। तर्हि अभिनवगुप्त एकादश शताब्दी। आगच्छन्तु, इतोपि महत्वपूर्णं प्रसङ्गं पश्यामः। एतदपि बहु महत्वपूर्णं। प्रायः परीक्षायाम् इतः एव प्रश्नाः समागताः भवन्ति, अतः एतदपि मनसि स्थापनीयम्। इदानीं पश्यामः ग्रन्थ एवं ग्रन्थकारः। ग्रन्थ एवं ग्रन्थकारः काव्यशास्त्रीय ये ग्रन्थाः सन्ति, ग्रन्थकाराणां नामानि अपि पश्यामः, तेषां समयः अपि पश्यामः। नाट्यशास्त्रम् आचार्य भरतस्य, समय ईसपूर्व द्वितीय शताब्दी। तथैव काव्य अलङ्कार भामस्य काव्य अलङ्कार, समयः अस्ति प्रायः 500 ईसपूर्व। तदेव काव्यदर्श, 3 काव्यदर्श, दण्डिनः काव्यदर्श 7वीं शताब्दी। काव्य अलङ्कार रस संग्रह, काव्य अलङ्कार सार संग्रह उद्भटस्य, समयः 8म शताब्दी के का उत्तरार्ध। काव्य अलङ्कार सूत्र कस्य? वामनस्य काव्य अलङ्कार सूत्र 5, समय 800 से 850 ईसापूर्व लगभग। तदेव काव्य अलङ्कार रुद्रटस्य काव्य अलङ्कार 9वीं शताब्दी का पूर्वार्ध में। धन्यालक आनंदवर्धन जी की धन्यालक 9वीं शताब्दी का उत्तरार्ध। काव्य मीमांसा राजशेखर काव्य मीमांसा 10वीं शताब्दी। अभिधा वृत्ति मात्रिका मुकुलवाट, अभिधा वृत्त मात्रिका मुकुलवाटस्य 10वीं शताब्दी का पूर्वार्ध। काव्य कौतुकः भट्टोत्तौत 10वीं शताब्दी के मध्य भाग। 10 रूपकः धनंजयस्य 10 रूपकः। अस्य समयः 10वीं शताब्दी का उत्तरार्ध। 10 रूपकं धनंजयस्य। 10 रूपकं कस्य कृते अस्ति? एवं प्रश्नः समागतः भवति। धनंजयस्य 10 रूपकं। तदेव अभिनव भारती नाट्यशास्त्रीय टीका, बहु महत्वपूर्ण, मनसि स्थापयन्तु। 11दश शताब्दी अभिनव भारती, अभिनवगुप्तस्य अभिनव भारती टीका। नाट्यशास्त्रीय ग्रन्थम् आधार्य उपरि एव अभिनवगुप्ताचार्य अभिनव भारती टीका लिखति। नाट्यशास्त्र ग्रन्थम् उपरि। तदेव धन्यालोकलोचनम् अभिनवगुप्ताचार्यस्य धन्यालोक आनन्दवर्धनस्य धन्यालोक ग्रन्थम् उपरि अभिनवगुप्त धन्यालोकलोचन टीका एव लिखितवान्। तदेव अभिनवगुप्तस्य काव्य कौतुकः विवरणं, काव्य कौतुक विवरण, काव्य कौतुक का विवरण अभिनवगुप्त। अस्य अपि महत्वपूर्णं स्थानं भजते। अभिनवगुप्तस्य नाट्यशास्त्रीय ग्रन्थोपरि अभिनव भारती टीका केन कृतमिति प्रश्नः एव भवति। अतः मनसि स्थापयन्तु, अभिनवगुप्ताचार्य भरतस्य नाट्यशास्त्रीय ग्रन्थोपरि अभिनव भारती टीका दत्तवान्। तथैव आनन्दवर्धनस्य धन्यालोक
ग्रन्थ उपरि अभिनवगुप्ता धन्यालोकरचनटीका लिखितवान्। तदेव कौतुकः काव्यकौतुकविवरणम् उपरि अपि अभिनवगुप्तः तदेव टीका दत्तवान्। इदानीं पश्यामः वक्रति जीवितं कुन्तकस्य वक्रति जीवितं 13 वक्रोति जीवितं कुन्तकस्य एकादश शताब्दी पूर्वार्धात् व्यक्ति विवेकः महिमा भट्टस्य व्यक्ति विवेकः एकादश शताब्दी के मध्यभाग। हाँ तदेव 15 सरस्वती कंठाभरणम भजराजस्य सरस्वती कंठाभरणम एकादश शताब्दी से 10,050 ईसा पूर्व लगभग श्रृंगार प्रकाश भजराजस्य श्रृंगार प्रकाशः श्रृंगार प्रकाशकस्य कृति अस्ति इति अपि प्रश्नः भवति कदा कदा। तथैव 16 पश्यन्तु 16 औचित्य विचार्यं क्षेमेन्द्रस्य औचित्य विचार्यं क्षेमेन्द्रस्य औचित्य विचार चर्चा क्षेमेन्द्रस्य औचित्य विचार चर्चा एकादश शताब्दी का उत्तरार्ध। तदेव क्षेमेन्द्रस्य अन्यः ग्रन्थः अस्ति कविकण्ठाभरणं नाट्यलक्षण रत्नाकश सागर नंदी एकादश शताब्दी काव्य प्रकाशः मन्मथस्य समयः कः इति प्रश्नः अपि समागतः भवन्ति। 10,050 क्षमतां 1050 1050 ईसा पूर्व एकादश शताब्दी का उत्तरार्ध एकादश शताब्दी 1050 1050। तदेव अलंकार सर्वस्य रुय्योकस्य अलंकार सर्वस्य द्वादश शताब्दी बागभट्ट अलंकार से बागभट्ट 12वीं शताब्दी काव्यानुशासनम हेमचंद्रस्य 12वीं शताब्दी नाट्य दर्पण रामचंद्र गुणचंद्र 12वीं शताब्दी का उत्तरार्ध। तथैव 23 भाव प्रकाशन शारदानाथस्य भाव प्रकाशन 13वीं शताब्दी चंद्रालक पीयूष वत्स जयदेवस्य चंद्रालक ग्रंथ 13वीं शताब्दी मध्यभाग साहित्य दर्पणकार विश्वनाथ कविराजस्य समयः 14दश शताब्दी विश्वनाथस्य मन्मथस्य आनन्दवर्धनस्य क्षेमेन्द्रस्य भजस्य एव भरतस्य प्रायः प्रश्न आगच्छति अतः मनसि स्थापयन्तु। साहित्य दर्पण विश्वनाथ कविराजस्य समयः 14दश शताब्दी एकावली विद्याधरस्य 12 शताब्दी ईसा पूर्व पश्यन्तु टिप्पणान् प्रति पश्यामः। कुवलयानन्द एक लक्षण ग्रन्थः अस्ति काव्यलक्षण कुवलयानन्द अप्यय दीक्षितस्य समयः अस्ति कुवलयानन्दकारः अप्यय दीक्षितस्य समयः तु षोडश शताब्दी। चित्रमीमांसा अप्यय दीक्षित वृत्तवार्तिककारः अप्यय दीक्षित रसगंगाधर पंडितराज जगन्नाथ 17वीं शताब्दी रसगंगाधरकार साहित्य दर्पणकार काव्य प्रकाशकार आनंदवर्धनकार क्यों आनंदवर्धन तो धन्यालककार पुनः भारतस्य नाट्यशास्त्रकार एतेषां समयः तु मनसि स्थापनीयं। रसगंगाधर 17दश शताब्दी तथैव विश्वनाथस्य 14दश शताब्दी मनसि स्थापयन्तु। तर्हि एतदासीत् अलङ्कार शास्त्राणां ग्रन्थानां काव्यशास्त्रीय ग्रन्थानां परिचय काव्य अलङ्कार ग्रन्थकाराणां समयोः कृतयश्च विषये वयम् अद्य चर्चा कृतवन्तः। यदि वीडियो उत्तमम् अनुभवन्ति परीक्षा उपयोगी चिन्तयन्ति तर्हि लाइक शेयर
सब्स्क्राइब अवश्यमेव कुर्वन्तु इति मम प्रार्थना निवेदनश्च। यतहि मम उत्साह अस्माकं ये कार्यकर्तृणः सन्ति, कार्यकर्ताः सन्ति, तेषां तु किम् उत्साह वृद्धिर्भविष्यति। अतः तत्प्रति एव दृष्टिं दर्शयन्तु। चैनल सब्सक्राइब कुर्वन्तु, लाइक शेयर अवश्यमेव कुर्वन्तु। अस्तु, विरमामि। धन्यवादः। जयतु संस्कृतं, जयतु भारतं, वन्दे संस्कृतमातरं। जय जगन्नाथ।